ओ स्थापक धर्म से सर्वधर्मस्विणी अवताय नम पवित्र चलित यहाँ पवित्र जीवन तथा पवित्रतास्वरूपिण्यै तस्यै देव्यै नमो नमः नमः श्रीयतिराजाय सुखस्वरूपाय स्वामिने स्वामिनेतापहारे ब्रह्म गुरुः साक्षात् परम् ब्रह्मा अस्मै श्रीगुरवे नमः नमः शिवाय शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं वि परमेश्वरः सर्वमङ्गलमाङ्गल्ये शिवे सर्वातसाधिके शरण्ये त्रयम्बके देवी नारायणी नमोऽस्तु ते या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः ॐ ॐकम् यजामहे सुगन्धिं पुष्टिवर्धनम् पूर्वारुकमिव वन्दनात् सुहृत्योकी मामृता ॐ मृषाय विद्महे महादेवाय धीमहि तन्नो रुद्रप्रचोदयात् विद्महे रामकृष्णाय धीमहि तन्नो परम आतया रामकृष्णाय विद्महे भीमहि तनो देव प्रचोदया च विद्महे शारदा देवे च धीमहि तन्नो हा माता प्रचोदया आत्मीश्वराय विद्महे धीमहि तन्नो विवेकानन्दप्रचोदयात् आत् लङ्कुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रप्रचोदयात् विष्णुपरीतधीमहि तन्नो लक्ष्मीप्रचोदयात् नारायणाय ना विद्महे वासुदेवाय धीमहि तन्नो विष्णुप्रचोदयात् शाचलाय विद्महे श्रीनिवासाय धीमहि तन्नो वेङ्कटेशप्रचोदयात् मुलनन्दनाय विद्महे गृङ्गणीसत्यभावाय धीमहि तन्नो मेणुगोपालस्वामि प्रचोदयात् य विद्महे वक्रतुण्डाय धीमहि तन्नादी प्रचोदयातु तन्ना दश भुज महागणपतिस्वामिप्रचोदयातु मैं ह्रीं श्रीं सर्वदेवदेवीस्वरूपाय श्रीरामकृष्णाय नमः सर्वदेवदेवीस्वरूपिण्यै श्रीशारदादीमे नमः विश्वाचार्याय विवेकानन्दाय योगीश्वरशिवाय श्री श्री श्रीविवेकानन्दगुरवे नमः